हरि ओम जयत्वो वारिवस्तो वारिवस्तेवो वस्विदा प्रारमयद्वेटतमाय कर्मणे हरि ओम आग्रहायाहि वेदरे गृहाणो हविदादे इहोदारस्मरिणे हरि ओम सन्नो देवे रवितरावो वन्दनेदरे संयोरविश्ववन्तुनः हरि ओम निश्ववाद प्रतिधन्न परत्वे याहिरा देवामवाङ्गेण त्रिश्वेमन प्रतिद्रोणाणोस्ताद्विद्यरक्तसत्तवेटैः तवभ्यमास आसुर्यापधञ्जनस्फुरितवर्धानः तमोविश्वग्निविश्वापदङ्गानसन्ध विशदविश्वफुल्काः सन्दुःखसोऽन्यतमोपाभागिरविधास्यादब्धः योनाधूरे अगसगं सौजां जग्नेमायुद्धे यतीरार्दरिडेद उदग्नेदिष्ठ प्रत्यादनश्वण्णमित्रागमोडदातिग्महेदे योनारादिगं समिदान चक्रे नीरं जग्नन्नसुर्कम् ओत्सवः प्रतिविद्याद्यस्पदावित्करणुदेव्याहन्यग्ने अवस्थिरादनहियादियोनाहं जामिमजां कृतने सत्रोणे उदयदानादसमदेयवेटयदेवदे ब्राह्मणे गादमेरदे विश्वाहन्यस्मे विराणि राजो जुम्नान् हरिया विद्राभिद्योदे वेदज्ञे भगवदानरियस्थानित्येन विराजमुक्तैः विप्रेण देश्वायुधोहणे विश्वेदस्मै रुदिनासारदृष्टिः अर्थामिदेशमलिङ्गो शर्वाक्सन्धे भावादाजलदामियङ्गेः सुस्वास्वसरदामर्दिरेम स्मै क्षत्राणि दारयेर्णद्योणे इहत्वाभोर्जादिरेदवत्मन्दोडावस्तद्दिवागं समनद्योणे क्रीडन्दस्वा सुमनसस्तमे भाविद्युम्नादस्तिवागं सोजनानाम् यस्वास्वस्वसुरण्याग्नोभयादिवसुमधारथेन तस्य त्रादाभवतस्य सखायस्तादित्यमारुढद्योढदे महोरुजामि बन्धुदावदवित्तन्मा विदर्गोदमागन्विहाय त्वन्नो अस्य वरदस्य यद्यहोदरयविटसुकृतोधमूढाः अस्वप्नजस्मरणयरुदेव अन्द्रासो वृदाश्रमेष्ठाः ये वारिवसद्रियञ्चोर्षद्याग्नेदपणः पान्दमूल ये भार्यवो मामधेयन्दे अग्नेवस्यन्दो अन्दन्दरिदाररक्षन् रक्षतान् सुमतो विश्वेधादिप्सन्दिपभुवनाः देवो विरावलिङ्गधन्यस्तो धास्तव प्रणेत्यस्यामभाजाने उभादगं सासूदय सत्यदादेन ठेजागृणह्यप्रजान अजादे अग्ने सविदाविदेव प्रतिष्ठों दस्यमानङ्ग्रे भाज दहार्दो रक्तः पाह्यस्मान् भोर्धविक्रमहाभद्यादे रक्षोहणं वाजिनमादिगन् मित्रं प्रतिष्ठोपयामि शर्मा सिसानो अग्ने कृतभे समेद्धसनोदिपादरडापादनग्धामः विद्योतिभ्यः बृहदावाः तग्गिदाविर्विश्वानि कृणदे महित्वा प्रादेवेर्माजास्सगदे दुरेभा सिसीदे शृङ्गे रक्षदे विनिक्षेः उदस्वानासो दिविषं दग्ने सिग्मायुधारक्षदे हन्दभावो इन्द्रं वो विरदस्प्यवामहे जनेभ्यः अस्माकमस्तु केवलः इन्द्रन्नरो नेमृदाः वन्दे यत्वा या इनदेति यस्थाः सूरो नरिषादानस्तगानालोमदेव्रदेवजात्सन्नः इन्द्रियाणि सत्कृतो जादेजनैर्भञ्जसो इन्द्रदानि आवृणे अनुदैरादिमहीन्द्रियाय सत्रा देवे समणवृत्ताहत्येः अणुक्षत्रमणसो यत्तेन्द्रदेवे विष्णुदेवशक्येः आयस्मिन् सप्तवासमातिष्ठन्ते स्वारो यथा क्रीडयतेर्घ्नश्रुतमहीन्द्रस्य घर्मोर्जिः आमासु वक्वेरि आसूर्यगं रोहयोधिभिः धर्मन्नसामन्त्रदातिभर्तिभर्जेष्ठङ्गिरवनशेगिरः इन्द्रवर्गादिनो बृहन्द्रवर्के विरर्किणः इन्द्रं बाणेन नोषध गायन्ति त्वाजायकृणोत्यन्त्यर्कमर्किणः ब्रह्माणस्वार्धक्रदभोद्भगं संयेमिरे अगमुहमुजे प्रभरे मामनेजामोदिष्टदागुण्णे सुमतिङ्गृहाणाः इदमिन्द्रकृपाय सत्यासं धैर्यमानस्य कामाः शिवेशयन्मा विषणादिशानस्तमीपुरावाध्याचिन्द्रमन्नः अगंहस यत्र दीपारज्यधानो नावेवजान्दोपरे हवन्दे प्रसम्भ्राजं प्रथमध्वराणाः अगमुहमुजं ऋडवै यज्ञानाम् अपान्नपादमस्मिनः हयन्दमस्मिन्नरयन्द्रियं दत्तमोजः दिनयन्द्रमुदोरिः नीरायच्छप्रदन्यतः अतस्पदन्तमीन्द्रियो अस्मात्मवितारते इन्द्रक्षत्रमभिभावमोजो जायतामृवचर्षणीनाम् अपानजोजनुमैत्रेन्द्रमुरं देवेभ्यो वृणोदलोकम् मृगोणदेवकजरोगरेटापरावतः आजगामः परस्याः श्रुगगं सगन्धाय पविमिन्द्रदेग्वां विशत्रोन्दाधिविमृधोणदस्वां विशत्रोन्विमृधोणदुवर्त्रस्य हनोनुजाम् इमन्यमिन्द्रवामितो मित्रस्याभिदारतः रागारमिन्द्रमविदारमिन्द्रङ्मवे सुखभगं सोरमिन्द्रामः उवेन जग्रमुरहोदमिन्द्रगे सुस्थिनो भगवादात्मिन्द्रः
मादे अस्यां जगदा वन्वरिष्ठा भगारि गोमारि वपरादे काय स्नो भृगे भैरवरोधे तव प्रियाद सोनरस्याम अनवस्ते रतमस्वाय दक्षन्दड्डावतिनं बरोह जीवन्दामः ब्रह्माण इन्द्रं हयन्दो हर्केरवर्धेन हेन्द्रबाबु ओम सहस्रशीर्षः पुरुषः सहस्राग्र सहस्रपादे सर्वं विश्वतो वृत्ताय अतदकर्दसां पुरां पुरुषदेवेदयं सर्वमहं यद्भूतं यत्संयमहं उदामृतत्वस्येषाणः यदन्नैरादियोहति एतावानस्य महिमान् ततोज्ञानास्य सपूर्णः पादोऽस विश्वाभूतानि त्रिवादस्यामृतं दिवि त्रिवादोद्भवधेत् पुरुषः पादोऽस्येहारुभात् पुनः ततो विश्वं जश्रामवे शासनानसनेभि तस्मात् विराजोदगोर्डः सगादोत्तरिक्षः स्वस्याद्गोर्मधो पुरः तत्पुरुषेण हविषः एव यज्ञमदन्वदन् वसन्तोऽस्याधेदार्घ्यमः एक शरद्धविः सप्तास्यासन्वरिदयः त्रिसप्तसमिते कृताः देवो यद्युज्यन्तनुभाणाः अवस्त्रं पुरुषं वसुं यज्ञं वर्गे प्रोक्षन् पुरुषं जातः तेन देवाय दन्द साज्यादे तस्मात् यज्ञात् सर्वभूतः समृद्धं मृषदाज्ञं पशुचक्रेवाहरजामि आरण्यात् ग्राम्याश्रे तस्मात् यज्ञात् सर्वभूतः यजस्सामायज्ञे चन्द्राविन्द्रयज्ञे तस्मादस्मायन्द येकेलो भयावः गावो यज्ञे तस्मात् जातामयः यत्पुरुषं यदतो यदावयम् मुखजिवस्यतो बाहो बाहोरामादारुषेदे ब्राह्मणस्य मुखाग्रेद बाहुराजन्यकृतः पूरोर्वसेभेषः अध्यागं श्रोत्रोऽजायम् चन्द्रमामनसो जातः चक्षो सूर्योऽजायम् मुखारिन्द्रश्चाग्निश्च प्राणादायुरजायत नाद्या आसे अन्तरिक्षम् तेज्ञोद्यौ समवर्तत अध्यागो निर्जसोटरादे तथा लोगागमयन् वेदाहमेदं पुरुषमहान्तमः आदित्यवर्णं नमस्सुभारे सर्वाणि रूपाणि विचित्रलेनः नामानि कृत्वा विवदने यदास्ते दातापुरस्तादुदारहार चक्रप्रविद्वान् परिशस्त्रस्रः तमेवं विद्वान् भवति नान्यवन्तामयन् विद्यते यज्ञेन यज्ञमैरदेवाः तवानि प्रथमान्यासन् ते गणकं महिमानस्य सन्ते यत्र पूर्वे साध्यासं देवाः ॐ नमो नारायणाय ॐ नमो वासुदेवाय ॐ नमो पुरुषोत्तमाय अग्रे सम्बोध प्रतितीरसाश्च विश्वकर्मणः समवर्तति तस्य द्वट्टा विरुद्धभूमेधि तत्पुरुषस्य समाजामध्ये एतादेवं वर्णमहान्तमः आदित्यवर्णमसः परस्तात् तमेवं विद्वानहुते भवति नान्यवन्दाविधेयाय प्रजापतिश्चरति अन्तः अजायमानो भवताविजायते तस्मैः परिजानन्द्रियोनिः मनीषीणां पदविच्छन्ति वेदसः यो देवेभ्यादपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋजाय ब्राह्मये ऋजं ब्राह्मं जनयन्तः देवाग्रेवन् तस्मैवं ब्राह्मणो विद्यात् तस्य देवाः संवदे वीर्येण लक्ष्मीः सपत्योः अहोरात्रे मासे नक्षत्राणि रूपाणि अस्मिन् व्यात्मनः इष्टं मनुष्यः अहं मनुष्यः सर्वं मनुष्यः हृदयं देवं विश्वाक्षं विश्वसंहरं विश्वनारायणं देवं चिरं परमं पदं विश्वतत्पराय नित्यं विश्वनारायणसंहरिं विश्वमेवेदं पुरुषस्य शुभदेवदे पदवी विश्वस्यात्मेश्वरं शाश्वतं शिवच्वं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणवरो योगिनात्मा नारायणः परः नारायणवरं नारायणः परः नारायणवरो ज्ञानं नारायणः परः यच्चकेन्द्रे सर्वं दृष्टे सर्वं व्याप्य नारायणस्य
अनन्तमुद्रेयं गतिगुं समुद्रेयन्तं विदुसमुखम् अस्मगोदप्रदेयासमुदयं च विदोमुखम् अतो रेटायस्यान्ते हाद्यावरदिशते लालमालकुलं भादे विश्वस्याय धनं महते सन्ततकं विदारे सुरं वज्यादो सन्निधम् तस्यान्ते सुरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्ववज्जिर्विशुदोमुखः सोऽग्रभगवरन्ते तन्नाहारमजरग्रे येवार्धमने सारे रस्मयस्तसनुता सन्धावयने वन्दे हमापादनमस्रः तस्य मध्ये वर्णिसगाहणियो गावस्तिरः नीललोहिताक्षस्ताभिद्युल्लेखे भास्वरः नीवारसुन्दरद्धन्मे वीरावासर्जनोः तस्यास्यामध्ये परमात्मा विस्थितः स ब्रह्मस्वराट् इदगं सत्यं परं ब्रह्मपुरुषं कृतविजलम् ऊर्ध्वरेदं विलोभाग्यमेश्वराय नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो वेदः प्रचोदयात् विष्णोर्नुतं वेद्यानि प्रबोधय्य पार्थिवानि मुखमेर्जयन्त्य अस्कभाय तत्तरकं सहस्रमेत्रमानस्वेदोरिधायो विष्णोरादिविष्णो प्रेटोदिविष्णो श्रद्धे विष्णो सूरदिविष्णो ओम जगस्य प्रियमभिवादस्य हरो यत्र देवदेवो मदन्ति विष्णो तदेव रवेम उत्सः प्रतद्विष्णस्तवदेवेर्याय मृगोणभेव प्रजरोगिरेक्षाः यस्योर्षदृढभैक्षमणेषु अधिक्षयन्ति भुवनानि विश्वः परोमात्रया धर्मप्रधान अदेव हित्वमण्डलश्रीमन्दे उभेदे विद्भरदे पृथिव्या विष्णोदे भद्वा परमसुत्से विचक्रमे पृथिवी मेढेदाम् एत्रार्विष्णमर्ढेर्दस्यन् द्वादशगीरयोजनासः पुरत्कृतिकं श्रीमादिकार श्रीर्देव पृथिवी मेढेदाम् विचक्रमे धर्तुतं महित्वा प्रदृष्टरस्त्रीयाणि शेषज्ञस्य नाम ओम हिरण्यवर्णां हरिणीं सुवर्णार्धसस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावहजातवेदो लक्ष्मीमणवजामिनीं यस्यां हिरण्यम् इन्द्रेरन्दावस्वं पुरुषाणः असौर्वाप्रदमध्यामस्यां प्रबोधने यं देवे वस्त्रे देवादेवे धृताम् तां ज्योतिरामिरण्यप्राकारामाद्रां जलं देयं वृत्तां तर्पयन्ते प्रिय विश्वमणो नगोरे ओ महादेवे विद्महे विष्णुभद्रे देमहे तन्नो लक्ष्मी प्रचोदयात् ओम ध्यादवे सोमरादिरोणितहादिवेदाः अनपरिणतिदुर्गानवेदानामे सुन्दरनिराजनिः तामग्निवन्तां तपसार्चन्ते वैरोचनीं चरवलेष्टाः दुर्गां देवीं दुर्गममध्ये रुद्रस्वरसे नमः अग्ने त्वमारिहाणव्यो अस्मत् स्वस्तिभिर्दुर्गानि विश्वाः तूश्च प्रत्येव फलान् पूर्वे पमाधोगाय संयोः
विश्वामिनो दुर्गादावे दशुन्दरनादावशादरे अग्ने त्रिवर्णसामिनानो अस्माकं भवत्यादरुणाः तदान्तरं सहमानमुग्रमग्निमुहे परम सदस्ताहादे सनत्परिषद्दुर्गानिवे स्वाध्यामद्देवोर्दुरिदाग्निः प्रत्रोनिगमेद्यो धरेधन सहोदरनव्यर्थत्सि स्वाञ्जाग्नेधर्मं विप्रयस्व मभ्यञ्जसोपगमागिरस्व वो वेदेट्रमयो हिन्दवेन्द्रवेट्रमसञ्जरेम आगस्य प्रेटमिदम्पदानो वैष्णवेन लोकहिमालयन्ता ओ कायनार्विन्हे कन्ये कुमारदेमहे तन्नो दुर्गे प्रचोदयात् ॐ जातवे सेणवामसो मरादि हिरोणिकः दिवेदाः दुर्गादेश्वरावे सुन्दन्दरिदाजतिः कामग्निवर्णान्तरसा ग्रन्थे वैराजने करवणेर्विड्डाः दुर्गां देवीं दुर्गमहं प्रबध्ये दुरन्दरसे नमः स्नेतम्बालयानव्योऽस्मान् स्वस्तिभिर्दुर्गानपि स्वाहा पूर्तभृत्यैर्भरानुर्विर्वादोगाय रविनायरञ्जोः विश्वामिनो दुर्गाः जातवे रस्सुन्दरनावादशादवर्षे अग्नेः त्रिवर्णसाकिनानो अस्माकं भवति विरातरुणाः तदाकर्म सहमानमुग्रमग्निमुहे परम सदस्ताहादे सनत्परिषद्दुर्गानवे स्वाध्यामद्देवोर्दुरिदाग्निः प्रचोदयात् धरेधरा सहोदरनव्यर्थत्सि स्वाञ्जाग्नेधर्मं विप्रयस्व मभ्यञ्जसोपगमागिरस्व गोविर्जेटमयोनिकन्दवेन्द्रवेन्द्रसञ्जरेम नागेशप्रेटमिदम्पदानो वैष्णवेन लोकहिमालयन्ता ॐ कात्यायनार्विन्हे कन्याकुमारदेमहे तन्नो आण्डादेवी प्रचोदयात् मेधा देवे धर्माणानागाः विश्वादिभद्रात्मनस्यमानाः ध्यायेष्टानसमानाः धृप्तान् बृहत्ते मृते श्रीराः विराजट्टरिडर्मवर्दे वित्र्या ब्रह्मागतश्रीरसद्भयाः विराजट्टच्छित्रामिन्दे गिरस्भद्रविनोणमे धे मेधां महीन्द्रोर्धात् मेधां देवी सरस्वती मेधा मे अशिलाभावादत्तां पुष्करस्रजा अप्सरार्दया मेधां धर्मेर्दयन्मणः देवी मेधादेतामा मेधाधर्मेर्घृता विश्वाहा आमां मेधाधर्मेश्वरो बाहिरण्यवर्णा जगदेरिहन्या ऊर्जस्वदेवयथा पिण्डमानातामा मेधाधुप्रतीकाधुरन्दा मयि मेधा मयि प्रजा मयि यज्ञत्रेणोदाद मयि मेधा मयि प्रजा मयीन्द्रेन्द्रियनोदाद मयि मेधा मयि प्रजा मयि सूर्यो ब्राजोदाद ओम हंसार विद्मे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् ओम सन्नो वादः प्रमदामाधरे स्वासन्नतमो सूर्यः आहानिसंभवन्द्रजगम्रात्रे प्रतीयताम् समुषाणो विरतसमादित्यमुदेदनः शिवानः सन्तमपवसुरलेकावरपदे माधेव्योमसन्द्रसे इडारे वार्दिवासमन्दासमन्दाभोर्यासमाभोज्यस्मयभासभोज योऽस्मान् वेडयञ्च भयं दैवः आवादवाहि वेदशमिवादवाहि द्रवः विश्वेशो देवानां दुर्दरीयसे दारिमो वादो वादा सिन्धो हरावरावदाः द्रवः तिरसो वादे गृहे मृतस्य मृदरिहितः तदो देवसेर्दो देवेणजां तदो महाभावाधावाद्वेणजां साम्भोर्मजागोर्णो हृदे प्रणायोगं विदारिषते इंद्रस्य ग्रहोर्गन्धा प्रपद्ये जगत्सास्वः साहयन्मयदेन वो प्रपद्ये गोर्भवद्ये वायुं प्रपद्येनार्थं देवतां प्रपद्ये बाणमाघरं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्ये ओं प्रपद्ये अन्तरिक्षमोर्वन्दरं बृहदङ्कर पर्वताद्रियावार स्वस्या स्वस्तिमान्तर्या स्वस्या स्वस्तिमानसानि प्राणापानभृत्योर्मापादं प्राणापानो मामाहनिष्ठं मणिमेधा मणिप्रजामणि अग्निर्देवदात् मणिमेधा मणिप्रजामणीन्द्रेन्द्रियन्दात् मणिमेधा मणिप्रजामणि सूर्यो ब्राजोर्धातु दिविरग्निभिः परिभातमस्मानरिटे बिरस्विनाथोपगेभिः अन्नो मित्रो वरुणामामहन्तामरदेशेन्द्रपृथ्वीपृथद्योः याणचित्रावधोदेरथावृतसगाः हिरादितरावृथा कस्ता सत्योपदानान्दगमेकामत्सन्दसः क्रीडार्धातुदेवसु अवेरुणसगे रामविदाजनधृणाम् सदम्भवा शूर्भिः मयस्सुभन्ना उपसेधुरन्द्रं प्रियमेधार्णयोरादपाराः स्वद्धान्तमोर्णिः भद्धान् सन्नो देवेरविटरावो भवन्तु वेदरे
संयोरविश्रवन्द्रः ईशानः भार्याणां जयन्ते गर्हणेन अभोजाजावेगजं सुमेत्राणाः वोढदे तनुर्मेत्र तस्मै भोजासर्योऽस्मान् वेटकिञ्च वयं देष्मः प्रदेष्टासि प्रदेष्टा बन्धो भोजास्मा प्रदेष्टायातिस्मै प्रदेष्ट सभोजा योऽस्मान् वेटकिञ्च वयं देष्मः आभोहिष्ठामुर्भवस्तानभोर्दीर्घादनं महेर्णाय रक्षसे योऽवस्वदमोरक्तस्य पादयदेणाः मातराः तस्मारङ्गमामोय सख्या जिन्वदा आवो जनयदा जनः पृथिवी शान्ता साग्निना शान्ता सामे शान्ता सुरग्निसमेत अन्धकं शान्तं दग्धाजिना शान्तं तन्मे शान्तं सुरग्निसमेत